मणिकर्णिकाष्टकम्। त्वत्तीरे मणिकर्णिके हरिहरौ सायुज्यमुक्तिप्रदौ वादन्तौ कुरुतः परस्परमुभौ जन्तोः प्रयाणोत्सवे मद्रूपो मनुजोऽयमस्तु हरिणा प्रोक्तः शिवस्तत्क्षणा त्वन्मद्याद् भृगुलाक्षणो गरुडगः पीताम्बरो निर्गतः इन्द्राद्याश्रितशाः पतन्ति नियतं भोगक्षये ये पुनर्जायन्ते मनुजास्ततोऽपि पशवः कीटाः पतङ्गादयः ये मातार्मणिकर्णिके तव जले मञ्जन्ति निष्कल्मषाः यायुज्येऽपि किरीटकौस्तुभधरा नारायणाः स्युर्नराः काशीधन्यतमा विमुक्तनगरी सालङ्कृता गङ्गया तत्रेयं मणिकर्णिका सुखकरी मुक्तिर्हि तत्किङ्करी स्वर्लोकस्तुलितः सहैव विभूतेः काश्या समं ब्रह्मणा काशीचोणितले स्थिता गुरुतरा स्वर्गो लघुत्वं गतः गङ्गातीरमनुत्तमं हि सकलं तत्रापि काश्यत्तु मा तस्यां सा मणिकर्णिकोत्तमतमा एतेश्वरो मुक्तिदः देवानामपि दुर्लभं स्थलमिदं पापोगनाशक्षमं पूर्वोपार्जितपुण्यपुञ्जगमकं पुण्यजनैः प्राप्यते दुःखोऽम्बोधिगतो हि जन्तु निवहस्तेषां कथं निष्कृतिः ज्ञात्वा तद्विविरञ्चिना विरचिता वारणासी शर्मदा लोकाः स्वर्गसुखास्ततोऽपि लघवो भोगात् पातप्रदाः काशीमुक्तिपुरी सदा शिवकरी धर्मार्थमोक्षप्रदा एको वेणुधरो धराधरधरः श्रीवत्सभूषाधरः योत्येकः किल शङ्करो विषधरो गङ्गाधरो माधवः ये मातर्मणिकर्णिके तव जले मञ्जन्ति ते मानवाः रुद्रा वा हरयो भवन्ति बहवस्तेषां बहुत्वं कथं त्वत्तीरे मरणं तु मङ्गलकरं देवैरपि श्लाघ्यते शत्रुस्तं मनुजं सहस्रनयने द्रष्टुं सदा तत्परः आयन्तं सविता सहस्रकिरणैः प्रत्युद्गतो भूत्सदा पुण्योऽसौ वृषगोतवा गरुडगः किं मन्दिरं यास्यति मध्याह्ने मणिकर्णिकास्रपनजं पुण्यं न वक्तुं क्षमः स्वीयैरब्धशतैश्चतुर्मुखधरो वेदार्थदीक्षगुरुः योगाभ्यासबलेन चन्द्रशिखरस्तत् पुण्यपारङ्गत रत्वीरे प्रकरोति सुप्तपुरुषं नारायणं वा शिवं कृच्छैः कोटिशतैः स्वापापनिधनं यच्चाश्वमेधैः फलं तत्सर्वे मणिकर्णिकास्रपनजे पुण्ये प्रविष्टं भवेत् श्रात्वा स्तोत्रमिदं नरः पठति चेत् संसारपातो निधिं तीत्वा पल्वलवत् प्रयाति सदनं तेजोमयं ब्रह्मणः।